दुर्गाष्टकम्। नमस्ते शरण्ये सीमेशानुकम्पे, नमस्ते जगद्वन्द्यपदारविन्दे, नमस्ते जगद्व्यापिके विश्वरूपे, नमस्ते जगत्तारिणि त्राहि दुर्गे, नमस्ते जगदचिन्तमानस्वरूपे, नमस्ते महायोगिनी ज्ञानरूपे, नमस्ते सदानन्दस्वरूपे, नमस्ते जगत्तारिणि त्राहि दुर्गे। अनाथस्य दीनस्य तृष्णातुरस्य क्षुधार्तस्य भीतस्य बद्धस्य जन्तो तमेका गतिर्देवी निस्तारदात्री। नमस्ते जगत्तारिणी त्राहि दुर्गे। अरण्ये रणे दारुणे शत्रुमध्ये अनले सागरे प्रान्तरे राजगेहे तमेका गतिर्देवी निस्तार हेतु। नमस्ते जगत्तारिणी त्राहि दुर्गे। अपारे महादुस्तरे अत्यंत घोरे विपत्सागरे मज्जन्यतां देहभाजं त्वमेका गतिर्देवी निस्तार नौका। नमस्ते जगत्तारिणी त्राहि दुर्गे। नमश्चण्डिके चण्डदोर्दण्डलीला समुत्खण्डिता खण्डा अशेषभीते त्वमेका गतिर्विघ्न सन्दोहन्त्री। नमस्ते जगत्तारिणी त्राहि दुर्गे। नमो देवी दुर्गे शिवे भीमनादे स्वरस्वत रुद्वन्त मोघस्वरूपे विभूति सजी कालरात्रिः स्वती त्वं। नमस्ते जगत्तारिणी त्राहि दुर्गे। तमेकजीतराधीता सत्यवादिन्नमयाजिता क्रोधना क्रोधनिष्ठा इडा पिङ्गला त्वं सुस्वम्न च नाडी। नमस्ते जगत्तारिणी त्राहि दुर्गे। शरणमपि शूराणां सिद्धः विद्याधराणां मुनिदनुज नराणां व्याधिभिः पीडितानां नृपति गृहीतगणानां दस्युभिस्त्रासीतानां तमसि शरणमेका देवी दुर्गे प्रसीद। इदं स्तोत्रं मया प्रोक्तम् आपदुद्धार हेतुकं त्रिसन्ध्यमेकसन्ध्यं वा पठनादेव सङ्कटात् मुच्यते नत्र सन्देह भुवि स्वर्गे रसातले। समस्तं श्लोकम् एकं वा यः पठेद भक्तितः सदा स सर्वदुष्कृतिं त्यक्त्वा प्राप्नोति परमां गतिं। पठनादस्य देवेशि किं न सिद्धति भूतले। स्तवराजमिदं देवी संक्षेपात् कथितं त्वयि। दुर्गाष्टकम्। नमस्ते शरण्ये सीमेशानुकम्पे, नमस्ते जगद्वन्द्यपदारविन्दे, नमस्ते जगद्व्यापिके विश्वरूपे, नमस्ते जगत्तारिणि त्राहि दुर्गे, नमस्ते जगदचिन्तमानस्वरूपे, नमस्ते महायोगिनी ज्ञानरूपे, नमस्ते सदानन्दस्वरूपे, नमस्ते जगत्तारिणि त्राहि दुर्गे। अनाथस्य दीनस्य तृष्णातुरस्य क्षुधार्तस्य भीतस्य बद्धस्य जन्तो तमेका गतिर्देवी निस्तारदात्री। नमस्ते जगत्तारिणी त्राहि दुर्गे। अरण्ये रणे दारुणे शत्रुमध्ये अनले सागरे प्रान्तरे राजगेहे तमेका गतिर्देवी निस्तार हेतु। नमस्ते जगत्तारिणी त्राहि दुर्गे। अपारे महादुस्तरे अत्यंत घोरे विपत्सागरे मज्जन्यतां देहभाजं त्वमेका गतिर्देवी निस्तार नौका। नमस्ते जगत्तारिणी त्राहि दुर्गे। नमश्चण्डिके चण्डदोर्दण्डलीला समुत्खण्डिता खण्डा अशेषभीते तमेका गतिर्विघ्न सन्दोहन्त्री। नमस्ते जगत्तारिणी त्राहि दुर्गे। नमो देवी दुर्गे शिवे भीमनादे स्वरस्वत रुद्वन्त। मोघस्वरूपे विभूति सजी कालरात्रिः स्वती त्वं नमस्ते जगत्तारिणी त्राहि दुर्गे। तमेकजीतराधीता सत्यवादिन्न मे आजिता क्रोधना क्रोधनिष्ठा इडा पिङ्गला त्वं सुस्वम्न च नाडी नमस्ते जगत्तारिणी त्राहि दुर्गे। शरणमपि शूराणां सिद्धः विद्याधराणां मुनिदनुज नराणां व्याधिभिः पीडितानां नृपति गृहीतगणानां दस्युभिस्त्रासीतानां तमसि शरणमेका देवी दुर्गे प्रसीद। इदं स्तोत्रं मया प्रोक्तम् आपदुद्धारहेतुकं त्रिसन्ध्यमेकसन्ध्यं वा पठनादेव संकटात् मुच्यते नत्र सन्देह भुवि स्वर्गे रसातले। समस्तं श्लोकम् एकं वा यः पठेद भक्तितः सदा स सर्वदुष्कृतिं त्यक्त्वा प्राप्नोति परमां गतिं। पठनादस्य देवेशि किं न सिद्धति भूतले स्तवराजमिदं देवी संक्षेपात् कथितं त्वयि दुर्गाष्टकम्। नमस्ते शरण्ये शिवे शानुकम्पे नमस्ते जगद्वन्द्यपदारविन्दे नमस्ते जगद्व्यापिके विश्वरूपे नमस्ते जगत्तारिणि त्राहि दुर्गे नमस्ते जगदचिन्तमानस्वरूपे नमस्ते महायोगिनी ज्ञानरूपे नमस्ते सदानन्दस्वरूपे नमस्ते जगत्तारिणि त्राहि दुर्गे। अनाथस्य दीनस्य तृष्णादूरस्य क्रुधार्तस्य भीतस्य बद्धस्य जन्तो तमेका गतिर्देवी निस्तारदात्री नमस्ते जगत्तारिणी त्राहि दुर्गे। अरण्ये रणे दारुणे शत्रुमध्ये अनले सागरे प्रान्तरे राजगेहे तमेका गतिर्देवी निस्तारहेतु नमस्ते जगत्तारिणी त्राहि दुर्गे। अपारे महादुस्तरे अत्यंत घोरे विपत्सागरे मज्जन्यतां देहभाजं तमेका गतिर्देवी निस्तारनौका नमस्ते जगत्तारिणी त्राहि दुर्गे। नमश्चण्डिके चण्डदोर्दण्डलीला समुत्खण्डिता खण्ड अशेषभीते तमेका गतिर्विघ्न सन्दोहन्त्री नमस्ते जगत्तारिणी त्राहि दुर्गे। नमो देवी दुर्गे शिवे भीमनादे स्वरस्वत रुद्वन्त मोघस्वरूपे विभूति सजी कालरात्रिः स्वती त्वं नमस्ते जगत्तारिणी त्राहि दुर्गे। तमेकजीतराधीता सत्यवादिन्न मे आजिता क्रोधना क्रोधनिष्ठा इडा पिङ्गला त्वं सुस्वम्न च नाडी नमस्ते जगत्तारिणी त्राहि दुर्गे। शरणमपि शूराणां सिद्धः विद्याधराणां मुनिदनुज नराणां व्याधिभिः पीडितानां नृपति गृहीतगणानां दस्युभिस्त्रासीतानां तमसि शरणमेका देवी दुर्गे प्रसीद। इदं स्तोत्रं मया प्रोक्तम् आपदुद्धारहेतुकं त्रिसन्ध्यमेकसन्ध्यं वा पठनादेव संकटात् मुच्यते नत्र सन्देह भुवि स्वर्गे रसातले। समस्तं श्लोकम् एकं वा यः पठेद भक्तितः सदा स सर्वदुष्कृतिं त्यक्त्वा प्राप्नोति परमां गतिं। पठनादस्य देवेशि किं न सिद्धति भूतले स्तवराजमिदं देवी संक्षेपात् कथितं त्वयि। इति विश्वसारतन्त्रे आपदुद्धारकल्पे दुर्गाष्टकम्।